तरी अस्याम नवम्याम मिगिल संस्कृत सभायाम प्रतिवार्षिक्याम नवम्याम मिगिल संस्कृत सभायाम सर्वेषां स्वागतम अयमस्ति महान सौभाग्यस्य विषयः वयम् अत्र उपस्थिताः तरी मन्ने सभाया प्रारंभः मंगलाचरणेन कर्तव्यः तदर्थं श्री धनपाल पंडिता महाभागा प्रार्थ्यन्ते बीच में खड़े हुए मध्य कह दीजिए कुछ संस्कृत में कह दीजिए संबोधन पूर्व का वक्तव्य है उपस्थिता सर्वे महानुभावः अध्यक्ष महोदय अहम भवतां सर्वेषाम् अग्रे वैदिक मंत्रेभ्यः मंगलाचरणं करिष्यामि हरि ओम मां जग्रतो दूरमुदैति दैवं तदुसुप्तस्य तथैवैति दूरंगमन् ज्योतिखं ज्योतिरेकं तन्मे मनः शिवसंकल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरं रेतं प्रजासु जस्मान्नरिते किंचन कर्म क्रियते तन्मे मनः शिवसंकल्पमस्तु जैन कर्माण्यपसु मनीखिणो यदने कृणवन्ति विदथे कुधीराः जदपूर्वं यक्षमन्तः प्रजानां तन्मे मनः शिवसंकल्पमस्तु जैनेदं भूतं भुवनं भविष्यत्परिगृहे तमृतेन सर्वं जेन यदनस्तायते सप्तहूता तन्मे मनः शिवसंकल्पमस्तु जस्मिन् ऋचः सामयजुगुंखि जस्मिन् प्रतिष्ठिता रथना भाविवाराः जस्मिश्चित्तग्ं सर्वमूतं प्रजानां तन्मे मनः शिवसंकल्पमस्तु सुखारथिरस्वानिव जन्मनुष्याणि नीयते भीसुभिर्वा जिन इव हृत्प्रतिष्ठन् जदजिरन् जविष्ठन् तन्मे मनः शिवसंकल्पमस्तु हरिः ओम साधु तरी भाषणात् प्राक् कस्यापि विदुषा भाषणात् प्राक् मन्ये उपस्थितानां परस्पर परिचयः साधु भवेत् तर्हि सर्वै स्व नाम पश्चात् तत्पश्चात् किं क्रियते इति विषये किञ्चित् वक्तव्यं तदहमेव प्रारप्स्ये यद् मम नाम अरविन्दशर्मा अहम् अस्मिन् विश्वविद्यालये तुलनात्मकधर्ममीमांसायाः अध्यापकः मम नाम शारदावर्मी इति संस्कृताध्यापिका अस्मि वास्तवनगरतः अत्र आगतस्मि आगतास्मि संस्कृतभारत्याः मम परिचयः अस्ति कार्यकर्त्री अध्यापिका नमो नमः
मम नाम गिरिधरः वस्तुतः बोस्टन्तः अस्मि अहमपि मम व्यवसाय तु सङ्गणकक्षेत्रे साफ्ट्वेर् इञ्जिनियर् अस्मि कार्येण संस्कृतविषये बहु आसक्तिः वर्तते संस्कृतभारत्याः कार्यकर्ता अपि अस्मि एकादशवर्षेभ्यः बोस्टन् नगरे संस्कृतं पठामि पाठयामि च संस्कृतभारत्याः संस्थायाः कार्यमपि कुर्वन् अस्मि मम नाम धर्मपाल शर्मा अहम् अत्र एकस्मिन् देवालये हिन्दुमन्दिरे पुरोहितरूपेण अवस्थितोऽस्मि विद्यार्थीजीवने अहम् अनेकासु ईदृशी प्रतियोगितासु आगच्छन् परं विंशति वर्ष पूर्वम् अनाभ्यासं संस्कृतभाषणस्य ईदृशी स्थिति परं ईदृशं वातावरणम् ईदृशान् महानुभावान् अवलोक्य अत्यन्त गदगदोऽस्मि अत्यन्त प्रसन्नोऽस्मि स्वं धन्यभूतो अहं सर्वेषां धन्यवादं करोमि मम नाम चमूकृष्णशास्त्री इति जन्म कर्णाटके मङ्गलूरु इत्यत्र अभवत् तिरुपतिनगरे राष्ट्रीयसंस्कृतविद्यापीठे शास्त्रीकक्षायां पठितवान् तत्पश्चात् 1981 आरभ्य पूर्णकालिककार्यकर्तृरूपेण संस्कृतप्रचारकार्यं करोमि प्रकृतं देहली मम केन्द्रमस्ति संस्कृतभारत्याः प्रकाशनप्रमुखः इति उत्तरदायित्वमस्ति तथैव संस्कृतसंवर्धनप्रतिष्ठानम् इति अपरं किञ्चित् संस्थानमस्ति तस्मिन् न्यासिमन्त्रीरूपेण कार्यं करोमि सर्वदा प्रवासरतः भवामि संस्कृतप्रचारकार्यार्थं मम नाम शान्ता श्रीवास्तव नमस्कारं संस्कृतं न जानामि मम नाम वनेसा ऐ एम् फ्रम् मोन्ट्रियल् ऐ एम् लर्निङ्ग् संस्कृत मम नाम रुक्मिणी अस्ति गतपूर्वात् तत्र कङ्कौडिया युनिवर्सिटि तत्र हिन्दु स्टडीस् चेर् हिन्दु स्टडीस् इण्डियन् फिलासफि इति कृत्वा अधुनैव एकवर्षपर्यन्तम् अवकाशः मिलितम् मम नामधेयः राजमणिः बस् मेरा नाम पवित्र सिंह भंडारी है बस उतना ही पक्के मम सीतारामशास्त्री बालसुब्रह्मण्यम् अहं कन्नडदेशे ओटावानगरात् अहं तत्र यदा अहं संस्कृतं पठामि पाठयामि इति बेसिक् प्रोफेशनल् चार्टर्ड् अकौण्टेण्ट् गणितः इदानीं निवृत्तः नमस्ते अहं डाक्टर् हेममूर्ति अस्मि आठवानगरे वसामि अहं वैमानिकतन्त्रज्ञा अस्मि तत्र संस्कृतभारत्याः कार्यकर्त्री अस्मि केनडादेशस्य नमस्ते मम नाम पद्मकुमारः संस्कृतभारत्याः पूर्णकालिकः अस्मि इदानीम् अमेरिका देशस्य सङ्घटनमन्त्री इति दायित्वे अस्मि केवल 23 वर्षेभ्यः पूर्णकालिकरूपेण कार्यं करोमि मूलतः केरळतः अस्मि संस्कृते विद्यावारिधिं प्राप्तवान् कालडी शङ्कर युनिवर्सिटितः इदानीं पूर्णकालिकरूपेण कार्यं कुर्वन् अस्मि केरलं जगया स्थानं त्रिशूर् मम नाम विजयमाथुर् नमस्कारः सर्वेभ्यो नमो नमः मम नाम हर्ष ठक्कर् अहं सङ्गणकक्षेत्रे इदानीम् आंशकालीन अध्यापकः अस्मि अहं टोरण्टो नगरात् अत्र आगतवान् अहं धन्योऽस्मि तर्हि प्रसङ्गात् पूर्वं किञ्चित् सूचयितुम् इच्छामि यद् आगामिनि वर्षे अस्याः
वार्षिकी संस्कृत सभाया दशमी संख्या मंगल ग्रंथ अभिवर्तिष्यते तरी तदवसरे किंचित विशिष्टं कर्तव्यमिति चिन्तयामि किंतु अस्मिन् क्षणे तु एतदेव निवेदयितुमिच्छामि यद् अत्रत्यैः जनैः विद्वद्भिः आगामिनि वर्षे अवश्यमेव आगन्तव्यं तस्यां विशेषसभायाम् अलङ्कर्तुं तर्हि इत्युक्त्वा श्री काशीमहोदय श्रीकृष्ण शास्त्रीमहोदयस्य परिचयः मन्ये दातव्यः किञ्चित् तु तत्र भवतैव दत्तं तर्हि श्रीकृष्णशास्त्रीमहोदयः संस्कृतभारती संस्थायाः संचालकरूपेण वर्तते पश्चात् भारतात् आगतः इति विशेषरूपेण धन्यवादार्हः पश्चात् तत्र भवन्तं कार्तजेन सम्भावयामि पश्चात् एतदपि कथयामि यत् तत्र भवान् अस्याः सभायाः अध्यक्षपदम् अलङ्कुर्यात् इति अत्र उपविश्य तर्हि श्रीकृष्णशास्त्रीमहोदय संस्कृतशिक्षणे गुणवत्ता भारतीयविद्यालयीयशिक्षासन्दर्भे इति विषयमधिकृत्य वक्ष्यति भवन्तं तद् किञ्चित् वक्तुं निवेदयामि अहं भवद्भ्यः सर्वेभ्यः अहं कृतज्ञः अस्मि अयम् अवसरः मह्यं दत्तः केनचित् अध्यक्षपदे अत्र उपस्थातव्यं तदर्थमहमस्मि अन्यथा विद्वत्तायां जीवनानुभवे च मत्तः ज्येष्ठाः अत्र बहवः सन्ति अहं तदर्थं योग्यः न भवतु नाम भवद्भिः आदिष्टः विद्यालय संस्कृतशिक्षणे गुणवत्ता भारतस्य विद्यालयीयशिक्षासन्दर्भे इति विषये किञ्चित् अहमत्र निवेदयामि कञ्चित् कालं यावत् अहं विषयान् निवेदयामि पश्चात् भवन्तः प्रश्नानपि प्रष्टुं शक्नुयुः अथवा भवदीय अभिप्रायानपि वक्तुं शक्नुयुः वस्तुतः अयं यः विषयः अस्ति विद्यालयीयशिक्षायां संस्कृतम् इति संस्कृत इन् स्कूल् एजुकेशन् इति भारतस्य संस्कृतस्य स्थितिगत्योः विषये अयं विषयः अत्यन्तं महत्त्वभूतः संस्कृतशिक्षणसन्दर्भे शिक्षायाः स्थानत्रयम् अस्ति अहं भारतसन्दर्भे वदन् अस्मि विद्यालयीयशिक्षा उच्चशिक्षा पारम्परिकशिक्षा इति तत्र त्रिषु अपि शिक्षास्थानेषु विद्यालयीयशिक्षास्थानम् अत्यन्तं महत्त्वभूतं कारणं उच्चशिक्षायाः कृते छात्रान् ददाति विद्यालयीयशिक्षा पारम्परिकशिक्षायाः कृते छात्रान् ददाति विद्यालयीयशिक्षा तथैव उच्चशिक्षायां पारम्परिकशिक्षायाञ्च अधीतवतां कृते वृत्तिकल्पनं करोति
शिक्षक वृत्तिं ददाति विद्यालयीय शिक्षा यतः विद्यालयीय शिक्षा व्यापका इति कारणेन तत्र शिक्षक अवसराः स्थानानि अधिकानि इति कारणेन सा विद्यालयीय शिक्षा एव उच्च शिक्षा जनानां तथैव पारंपरिक शिक्षा जनानां कृते उद्योग अर्थात जॉब इति वृत्ति अवसरं विद्यालयीय शिक्षा ददाति एवं विद्यालयीय शिक्षा एव छात्रान् ददाति अन्य शिक्षयोः कृते विद्यालयीय शिक्षा एव वृत्तिं ददाति अन्य शिक्षा याम अधीतवतां कृते एवं सत्यपि भारते संस्कृत शिक्षण संदर्भे अत्यंतम् उपेक्षितम् इत्युक्ते उपेक्षिततमं स्थानं नाम विद्यालयीय शिक्षा भवन्तः स्मरन्तु एकवारं भवतां एव स्मृतिं चालयन्तु भवतां जीवितकाले यदा कदापि यस्मिन् कस्मिन् अपि सम्मेलने यस्यां कस्यांचित् संस्कृतसभायां संस्कृतस्य कस्यांचित् एकस्यां वेदिकायां संस्कृतशिक्षणे विद्यालयीयशिक्षायाः समस्यानां सन्दर्भे परिहारसन्दर्भे यदा कदापि एकेन यत्र कुत्रापि भाषणं कृतं किम् एकं पेपर् प्रेसेण्टेशन् अभवत् किं कापि चर्चा अभवत् किम् न इति उत्तरं यतः यदा कदापि यत्र कुत्रापि न अभवत् न सेंट्रल संस्कृत बोर्ड सन्दर्भः स्यात् एनसीईआरटी सन्दर्भः स्यात् कस्मिन्नपि एतन्मध्ये अद्य पर्यन्तं एतद्विषये चर्चा न जाता या कापि इदानीं सम्मेलनं स्वीकरोतु विश्वसंस्कृतसम्मेलनानि स्वीकरोतु भारते यावन्ति सम्मेलनानि भवन्ति तानि पश्यतु यत्र कुत्रापि विद्यालयीयशिक्षायाः शिक्षकाणां प्रातिनिध्यं न भवति आह्वानं न भवति उच्चशिक्षायाः भवति पारम्परिकशिक्षायाः भवति विद्यालयीयशिक्षासु विद्यमानविदुषां पण्डितानाम् आह्वानं न भवति एकः विषयः अहं किञ्चित् सम्भवतः मम या स्थितिः अस्ति सा वक्तव्या भवति अहम् अभावात्मकरूपेण वदन्नस्मि इति मा चिन्तयतु केचन भावात्मकविषयाः अपि सन्ति अहं तान् अनन्तरं वदामि एकेपि परन्तु समस्या प्रथमम् अस्माभिः अवगन्तव्या विषयः अवगन्तव्यः अतः अहं कतिचन सत्यानि तथ्यानि भवतां सम्मुखे स्थापयन्नस्मि एतेषां प्रातिनिध्यं न भवति इत्यत्र उदाहरणानि इदानीं सेंट्रल् संस्कृत बोर्ड् इति पूर्वमासीत् इदानीं तस्य पुनर्रचनां कृत्वा तत्र केन्द्रीयसंस्कृतपरिषत् इति नामकरणं कृतवन्तः चतुस्त्रिंशत् जनानां तत्र सदस्यत्वम् अस्ति तस्मिन् केन्द्रीयसंस्कृतशिक्षा एतद् परिषदि उच्चशिक्षायाः प्रातिनिध्यमस्ति पारम्परिकशिक्षायाः प्रातिनिध्यमस्ति विद्यालयीयशिक्षायाः प्रातिनिध्यं नास्ति सर्वेषु राज्येषु टेक्स्ट् स्कूल् टेक्स्ट् बुक् बोर्ड् भवति तत्र अध्यक्षः भवति विश्वविद्यालयस्य प्राध्यापकः यः कदापि विद्यालये संस्कृतं न पाठितवान् अधिकांशसदस्याः भवन्ति विश्वविद्यालयमहाविद्यालयादिषु पाठयितारः द्वित्राः स्कूल् शिक्षकाः भवन्ति अन्ये परन्तु सर्वे तत्रत्याः येषाम् अत्र प्रत्यक्षपाठन अनुभवः नास्ति कतिचन उदाहरणानि वदामि किमर्थम् एवं जायमानमस्ति इति अपि च शिक्षकाः विद्यालयीयशिक्षणे शिक्षायां विशेषतः विद्यालयीयशिक्षायां पाठ्यक्रमः छात्राः पाठनपद्धतिः शिक्षकाः शिक्षकप्रशिक्षणं पुनः मूल्याङ्कनपद्धतिः इति षट् विषयाः मुख्यभूताः भवन्ति पाठ्यक्रमः पाठ्यपुस्तकानि पाठनपद्धतिः पुनश्च शिक्षकाः शिक्षकप्रशिक्षणव्यवस्था पुनः मूल्याङ्कनपद्धतिः इति एते अपि विषयाः कथं सन्ति इति एकवारं सिंहावलोकनं कुर्मः या पाठनपद्धतिः अस्ति अधिकांशतः केषुचित् राज्येषु गतसु दशसु वर्षेषु गतेषु
किञ्चित् परिवर्तनानि जातानि जायमानानि सन्ति. अधिकांशतः यथा नाम कथ्यते व्याकरण अनुवादपद्धतिः इति ग्रामर ट्रान्स्लेशन् मेथड् इति एषा पद्धतिः एषः विधिः अनुस्रियते. एतत् भारते कदा आगतं व्याकरण अनुवादपद्धतिः? यदा भारते इङ्ग्लिश् शिक्षणस्य प्रारम्भः अभवत् तदा एतद् ग्रामर ट्रान्स्लेशन् मेथड् इङ्ग्लिश् भाषाशिक्षणे भारते आगता. तदनन्तरं यदा आङ्ग्लेयाः नूतनशिक्षाव्यवस्थाम् आनीतवन्तः तदा नूतनशिक्षाव्यवस्थायां मेकाले अनन्तरकाले संस्कृतपाठनं कथं भवेत्? तदा आङ्ग्लेयाः यया पद्धत्या संस्कृतं पठितवन्तः ते तु ताम् एकामेव पद्धतिं जानन्ति स्म नवदशशतके. अनन्तरभाषाशिक्षणस्य अन्यविधयः सर्वे अनन्तरम् आगताः. 1880s अनन्तरं हिब्रू रिवैवल् मूमेण्ट् मध्ये इस्रेल् मध्ये डैरेक्ट् मेथड् इत्यस्य प्रथमप्रयोगः अभवत्. तस्य डैरेक्ट् मेथड् इति नामकरणम् अनन्तरम् अभवत्, परन्तु तस्य प्रथमप्रयोगः तत्र अभवत्. 1920 मध्ये डैरेक्ट् मेथड् आगतं. तदनन्तरं सेकेण्ड् वर्ल्ड् वार् परिणामरूपेण अनन्तरं तत्र बिहेवियरल् अप्रोच्, स्ट्रक्चरल् अप्रोच्, अनन्तरं सिचुवेशनल् अप्रोच् आगतं. 70s मध्ये पेट्रो बूम् अनन्तरं तत्र कम्युनिकेटिव् अप्रोच् आगतं. गल्फ् मध्ये ते पेट्रो जनानां कृते अल्पेन कालेन अन्यान्यदेशेषु गत्वा मार्केटिङ्ग् करणीयमासीत्, तदर्थम् अल्पेन कालेन इङ्ग्लिश् शिक्षणीयमासीत्, तदर्थं कम्युनिकेटिव् अप्रोच् आगतं. तदनन्तरं फङ्क्षनल् अप्रोच्, नोशनल् अप्रोच्, फङ्क्षनल् नोशनल् अप्रोच् इत्यादि अन्यान्य तत्काले एव. अपि च 1920s अनन्तरं आफ्रिकादिदेशेषु अपि च अन्यान्य कोलोनियल् कण्ट्रीस् मध्ये भाषाशिक्षणस्य इङ्ग्लिश् शिक्षणस्य भिन्नभिन्नप्रयोगाः अभवन्. एतदहं भाषा. तर्हि ग्रामर ट्रान्स्लेशन् मेथड् इति यत् प्राचीनं, 2000 वर्षप्राचीनं लेटिन् भाषाशिक्षणे आसीत्, अनन्तरं ग्रीक् शिक्षणे आसीत्, अनन्तरं एतत् इङ्ग्लिश् शिक्षणे आसीत्, तथा इङ्ग्लिश् शिक्षणस्य अनुकरणरूपेण भारते संस्कृतपाठने तत्र ग्रामर ट्रान्स्लेशन् मेथड् आगतम् आङ्ग्लशिक्षणविद्यालयेषु. तस्य अनुकरणं कुर्वन्तः कियत् पर्यन्तं गतवन्तः चिन्तयतु. गुजराततः अत्र अस्ति हर्षद्भाई, महाराष्ट्रतः कोऽपि अत्र अस्ति यस्य शिक्षणं महाराष्ट्रे अभवत् इति. भवान् विद्यालये यदा संस्कृतं पठितवान् लट् लक पट् धातोः लट् लकाररूपं कथं पठितवान् वदतु. भवान् न तीतः अन्ति न पठितवान्. भवान् पठामि, पठावः, पठामः, पठसि, पठतः, पठतः, पठति, पठतः, पठन्ति इति पठितवान्. सत्यमस्ति किल? पश्यतु, महाराष्ट्र गुजरात् राज्यद्वयं विहाय अन्यत्र समग्रभारतदेशे पाठः भवति पठति पठतः पठन्ति, पठसि पठतः पठता, पठामि पठावः पठामः. परन्तु इदानीमपि महाराष्ट्र गुजरात् राज्यद्वये तथा पाठः न भवति, विपरीतक्रमेण पाठः भवति. पठामि पठावः पठामः, पठसि पठतः पठता, पठति पठतः पठन्ति इति. किमर्थम्? इङ्ग्लिश् मध्ये फस्ट् पर्सन्, सेकेण्ड् पर्सन्, थर्ड् पर्सन् इति अस्ति. तदनुकरणरूपेण संस्कृतव्याकरणस्य पुनर्लेखनम् अभवत् भण्डार्कर् महोदयेन आरम्भः कृतः. एषः भण्डार्कर् महोदयः महान् विद्वान्, तत्र तद्विषये मम किमपि एतन्नास्ति, अश्रद्धया अहं न वदन्नस्मि. परन्तु संस्कृतशिक्षणे स्ट्राटेजिक् एरर्स् कदा कदा अभवन् इति यदि पश्यति चेत् एतदपि एकं. सो तत्र सर्वत्र तथैव प्रथमपुरुष, मध्यमपुरुष, उत्तमपुरुष इति संस्कृतपरम्परा चेत् आङ्ग्लप्रभावितपरम्परायाम् एतस्यां तेषु तस्मिन् राज्यद्वये अद्यापि वदन्ति तत्र प्रथमपुरुष, द्वितीयपुरुष, तृतीयपुरुष इति पाठः. भवान् एवमेव पठितवान्, प्रथमपुरुष, द्वितीयपुरुष, तृतीयपुरुष इति. एकं लघु उदाहरणं, एषा या पद्धतिरस्ति व्याकरण अनुवादपद्धतिः, व्याकरणपाठः करणीयः. व्याकरणपाठः मास्तु इति अहं न कथयन्नस्मि. एतावदेव विचारः अस्माभिः
भवद्भिः विद्वद्भिः चिन्तनीयः व्याकरणमाध्यमेन भाषां पाठयति वा भाषामाध्यमेन व्याकरणं पाठयति वा तावानेव भेदः अन्यत्र सर्वत्र सर्वासु भाषासु प्रथमं भाषां पाठयति भाषामाध्यमेन व्याकरणं पाठयति संस्कृते व्याकरणस्य माध्यमेन भाषां पाठयति आङ्ग्लशिक्षणेऽपि पञ्चशतवर्षाणि यावत् एवम् आसीत् नवदशशते विंशतिशतशताब्दस्य आरम्भे अपि कोलोनियल् कण्ट्रीस् मध्ये आङ्ग्लशिक्षणस्य एवमेव आसीत् व्याकरण अनुवादपद्धत्या पाठः भवति स्म डैरेक्ट् मेथड् इति या पद्धतिरस्ति तस्याः इङ्ग्लिश् शिक्षणे प्रथमप्रयोगः अभवत् नाम औपचारिकरूपेण तस्याः पद्धतेः स्वीकारः अभवत् 1920 मध्ये 1920 मध्ये तदानीन्तन इङ्ग्लिश् एजुकेशन् बोर्ड् यदस्ति लण्डन् मध्ये तैः यदा कोलोनियल् कण्ट्रीस् मध्ये इङ्ग्लिश् डैरेक्ट् मेथड् द्वारा पाठनीयम् इति यदा नियमः कृतः तदा यूरोप् मध्ये अन्यान्यदेशेषु च यत्र तदानीन्तन इङ्ग्लिश् विद्यालयानां नाम आसीत् ग्रामर् स्कूल्स् इति नाम एव ग्रामर् स्कूल्स् तत्रत्य शिक्षकाः सर्वे विरोधं कृतवन्तः कारणं तेषाम् आङ्ग्लशिक्षकाणामेव लेङ्ग्वेज् काम्पिटेन्सि नासीत् पश्चात् तदा एव आरम्भः अभवत् ओरियेण्टेशन् प्रोग्राम्स् इति शिक्षकाणां निरन्तरम् ओरियेण्टेशन् प्रोग्राम्स् कृतवन्तः चतुर्वर्षपर्यन्तं 1924 मध्ये तदा चतुर्वर्षाणां प्रयत्नानन्तरं तत् डैरेक्ट् मेथड् प्रत्यक्षपद्धतिः आङ्ग्लशिक्षणे व्यवहारे आगता अहमेतत् सर्वं हिस्ट्री आफ् लेङ्ग्वेज् टीचिङ्ग्तः उद्धृत्य वदन्नस्मि तथ्यानि इतिहासस्य सत्यानि सो तर्हि संस्कृतशिक्षणे या व्याकरण अनुवादपद्धतिरासीत् आगता इङ्ग्लिश् अनन्तरं ततः पूर्वम् अनुवादमाध्यमः नासीत् इत्यत्र प्रमाणं किम् इति भवान् पृच्छेत् मां यदि पृच्छति संस्कृतशिक्षणे अनुवादपद्धतिः न आसीत् ब्रिटिश् पूर्वकाले इत्यत्र एकमेव प्रमाणं पर्याप्तं भवतां कृते यत् मेनुस्क्रिप्ट् राशिं पश्यतु पाण्डुलिपिग्रन्थराशि पञ्चचत्वारिंशत् लक्षपाण्डुलिपिग्रन्थाः सन्ति एतावत्सु पाण्डुलिपिग्रन्थेषु संस्कृतस्य भाषानुवादस्य एकमपि मेनुस्क्रिप्ट् न लभ्यते संस्कृतव्याख्यानानि लभ्यन्ते अनुवाद कदापि न आसीत् भाषानुवादः अनन्तरम् आगतः संस्कृतवाङ्मयस्य इङ्ग्लिश् अनुवादः फ्रेञ्च् अनुवादः जर्मन् अनुवादः यदा यूरोप् निमित्तम् अभवत् तदनन्तरं हिन्दी अनुवाद अन्यान्यभाषा अनुवादकार्याणाम् आरम्भः अभवत् ततः पूर्वं संस्कृतग्रन्थानां भारतीयभाषासु अनुवादः न भवति स्म यतः एकमपि तादृश मेनुस्क्रिप्ट् न लभ्यते संस्कृतस्य संस्कृतव्याख्यानानि भवन्ति स्म संस्कृतग्रन्थानामपि अध्ययनं संस्कृतमाध्यमेन भवति स्म न तु अन्यभाषामाध्यमेन तर्हि ब्रिटिश् काले संस्कृतशिक्षणपद्धतिपरिवर्तनम् अभवत् संस्कृतशिक्षणे आरम्भे एवं रटनस्य आवश्यकता न भवति स्म यतः काव्यानां माध्यमेन बालरामायणद्वारा पञ्चतन्त्रकथाद्वारा एवं काव्यानां माध्यमेन भाषापरिचयः कार्यते स्म तत्पश्चात् सामान्यव्याकरणपाठः भवति स्म अनन्तरं काव्यव्याकरणपाठं युगपत् गच्छति स्म न केवलं काव्यपाठः न केवलं व्याकरणपाठः काव्यव्याकरणपाठद्वयं युगपत् गच्छति स्म तत्पश्चात् शास्त्राध्ययनम् अन्यशास्त्राध्ययनं प्रचलति स्म एवं पाठनपद्धतिरासीत् तर्हि ब्रिटिश् काले या संस्कृतपाठनपद्धतिपरिवर्तनं जातं तेन संस्कृतस्य ह्रासस्य वेगेन अन्यान्यकारणैः अपि संस्कृतह्रासः जातः परन्तु वेगेन ह्रासस्य प्रारम्भः अभवत् परन्तु यद्यपि संस्कृतस्य ह्रासे संस्कृतशिक्षणस्य ह्रासे ऐतिहासिककारणानि सन्ति सामाजिककारणानि सन्ति तथापि तेषाम् अत्र इदानीमहं स्पर्शं न करोमि सन्दर्भ अभावात् परन्तु शिक्षणसन्दर्भे यदि चिन्तयामः ब्रिटिश् काले ब्रिटिश् शासनकाले यानि त्रीणि चत्वारि कार्याणि अभवन् पञ्चविधकार्याणि तेन संस्कृतस्य महती हानिः जाता संस्कृतशिक्षणस्य एकं तु पाठनपद्धतिः मया उक्ता द्वितीयं तु संस्कृतस्य निर्जीवभाषात्वेन प्रचारः प्रभावकरणं द्वितीयं तृतीयं
ब्रिटिश शिक्षा व्यवस्था मेकाले काल पर्यंतम भारते सा विद्या या विमुक्तये इति लक्ष्यम आसीत्। परंतु मेकाले तस्य परिवर्तनं कृतवान् सा विद्या या नियुक्तये, विमुक्तये इति स्थाने नियुक्तये इति आगतम्। संस्कृत शिक्षणस्य लक्ष्य परिवर्तनं जातम्। अपि संस्कृत विद्यालये अपि संस्कृत शिक्षणं नियुक्तये अभवत्। पारंपरिक शिक्षायाः स्थगनम् अभवत्। एक महती मूलभूत कुठाराघातः जातः। तदतिरिच्य वेतने भेदः तदा यदासीत् इदानीमपि संभवतः रुक्मिणी महोदय शारदा महोदय भवन्तः भवतां छात्र जीवनस्य कालं स्मरन्ति चेत् अरविंद महोदय आदे भवन्तः जानीयुः यत् तस्मिन् काले स्वातंत्र्य पूर्व काले सर्वेषु अपि महाविद्यालयेषु विद्यालयेषु यदि विज्ञान शिक्षकस्य वेतनं गणित शिक्षकस्य वेतनं इतिहास शिक्षकस्य वेतनं यदि प्रतिमासं सार्धशत रूप्यकाणि भवन्ति स्म संस्कृत शिक्षकस्य वेतनं सप्तति रूप्यकाणि भवन्ति स्म। केवलं संस्कृत शिक्षकस्य, अन्य सर्व शिक्षकाणां वेतनं अधिकं भवति स्म एतस्य अर्धम्। एषः इतिहासः। डॉक्युमेंट सर्वं दृष्ट्वा अहम् एतत् वदन् अस्मि। समाजे संस्कृत विषये हीनभावना निर्मिता, छात्राणां मनसि अपि संस्कृतस्य हीनभावना निर्मिता, स्वयं संस्कृतज्ञेषु अपि हीनभावना निर्मिता। यत् हीनभावना निर्माणे अपरमपि कारणमस्ति, तदा ब्रिटिश जनानाम् आङ्ग्लजनानां अधिकारिणां स्नेहसम्पादनाय कारणत्रयम् आसीत्। तत्र त्रीणि कारणानि प्रयोजनानि भवन्ति स्म, इङ्ग्लिश् भाषणं, अश्वारोहणम् अश्वचालनं, सूट् धारणम्। एतत्त्रयं तत्र आङ्ग्ल अधिकारिणां स्नेहसम्पादनाय त्रीणि कारणानि भवन्ति स्म। संस्कृतशिक्षकः तत्त्रयमपि कर्तुं न शक्नोति स्म, तदपि एवं भिन्नभिन्नकारणानि। इदानीं वेतनमानं किमर्थम् एवं भेदः तदा आसीत्? केवलं स्वातन्त्र्यपूर्वकालेन स्वातन्त्रोत्तरकाले अपि पारम्परिकसंस्कृतशिक्षणे एषा एव। इदानीमपि समग्रभारतदेशे यत्र शास्त्रीय आचार्य मध्यमशास्त्रीय आचार्य इति कक्षाणां पाठः भवति, अथवा साहित्यविद्वत् इत्यादि ट्रेडिशनल् टैटल्स् यत्र पाठ्यन्ते, पारम्परिकविद्यालयाः 5,000 संस्कृतविद्यालयाः सन्ति, तत्र वेतनव्यवस्था का अस्ति? इदानीन्तनमपि मध्यमा इति या कक्षाः याः भवन्ति ताः प्लस् टु लेवल् तत्समाः। प्लस् टु लेवल् इत्युक्ते आङ्ग्लव्यवस्थायां हायर् सेकेण्डरि इति कथ्यते। आङ्ग्लशब्दाः स्कूल् एजुकेशन् मध्ये प्रैमरि, अप्पर् प्रैमरि, सेकेण्डरि, हायर् सेकेण्डरि इति विभागः। पारम्परिकशिक्षणस्य प्रथम पूर्वमध्यम उत्तरमध्यम इति एषा व्यवस्था। उत्तरमध्यम मध्यम पूर्वमध्यम उत्तरमध्यम कक्षा इत्युक्ते सेकेण्डरि एण्ड् हायर् सेकेण्डरि। समग्रभारतदेशे अद्यापि मध्यमकक्षासु पाठयितॄणाम् अध्यापकानां वेतनं भवति प्रैमरि एण्ड् अप्पर् प्रैमरि लेवल् वेतनं, न तु सेकेण्डरि लेवल्। शास्त्री आचार्यकक्षयोः पाठः भवति बि ए एम् ए लेवल् उच्चशिक्षायाः, परन्तु तेषां वेतनं भवति सेकेण्डरि लेवल् टीचर्स्। अद्य अपि ब्रिटिश् काले आरम्भः अभवत्, स्वतन्त्रभारते अपि कोर्स् करेक्षन् न अभवत्। किमर्थं न अभवत् अहम् अनन्तरं वदामि। सो अतः अपि तत्र एतद् हीनभावना आगता, अथवा सर्वे तत्र गमनस्य आकर्षणं न भवति स्म इत्यादि इत्यादि। सो एवं ब्रिटिश् काले योजनापूर्वकं मेकाले द्वारा तत्र योजनापूर्वकम् एतादृश्याः व्यवस्थाः कार्याणि अभवन्। तेषां कारणेन स्वतन्त्रभारते अपि तस्य पुनः परिष्कारः न अभवत्। अतः एवं पुनः पाठ्यपुस्तकानि अपि कारणानि, पाठ्यपुस्तकमपि कारणमस्ति। पाठ्यपुस्तकं किमर्थं? तत्र विश्वविद्यालय विद्वान् कश्चन महान् विद्वान् अत्र यस्य प्राथमिकपरिचयस्य ज्ञानं नास्ति सः शिक्षकः,
बिहार मध्ये उदाहरणार्थं षष्ठकक्षायां संस्कृतपाठस्य प्रारम्भः भवति प्रथमपाठे तत्र एकस्मिन्नेव पाठे लट्लकारस्य रूपाणि सन्ति लृट् रूपाणि सन्ति पुनः क्त्वा प्रत्ययः अपि अस्ति प्रथमपाठे चतुर्थपाठे सन्नन्त एतत् जिगमिष्यति चिकीर्षति इत्यादि क्रियापदानि एकस्मिन् पाठे सन्नन्तस्य एकादश धातवः दत्तः चतुर्थपाठे पञ्चमपाठे पश्यतु कुत्रापि एतत् पाठानन्तरं व्याकरणम् इति भवति किल पाठस्य अन्ते व्याकरणम् इति कश्चन अंशः भवति पञ्चमपाठे इदानीं सन्धि समासः इत्युक्ते किं विग्रहः इत्युक्ते किम् इति कुत्रापि पाठः न अभवत् परन्तु पञ्चमपाठे उपपदसमासः अस्ति कुम्भकारः इति कुम्भं करोति इति कुम्भकारः उदाहरणं दत्तं कल्पनं करोतु इतोपि तस्याहं षष्ठकक्षायाः प्रथमवर्षस्य पाठ्यपुस्तकस्य द्वित्राणि उदाहरणानि उक्तवान् यदि सर्वस्य वर्णनं करोमि भवन्तः हार्ट् अटाक् भवेत् तादृशी स्थितिः केवलं बिहारस्य इति मा चिन्तयतु बहूनां राज्यानां पाठ्यपुस्तकानाम् अद्य अपि एषा एव स्थितिः बहूनां राज्यानां तर्हि बिहार् राज्ये अहम् एतत् 2007 वर्षे एव तदा स्टाटिस्टिक्स् स्वीकृतवान् एन् सि आर् टि प्रति पञ्चवर्षम् एकम् एजुकेशनल् सर्वे करोति तस्य एतत् सर्वं स्वीकृत्य बिहार् मध्ये स्कूल् एजुकेशन् मध्ये कति छात्राः सन्ति तत्र संस्कृतं बै डिफाल्ट् सर्वे 95% छात्राः संस्कृतं पठन्ति तत्र कति छात्राः सन्ति इति अहं दृष्टवान् केवलम् एतन्मध्ये एव तत्र षष्ठकक्षातः आरभ्य द्वादशकक्षापर्यन्तं 16,00,000 संस्कृतं तस्मिन् वर्षे पठन्ति स्म तर्हि 16,00,000 तेषां मनसि संस्कृतं कठिनम् इति भावना भवति तर्हि संस्कृतकक्षा इत्युक्ते संस्कृतं कठिनम् इति भावनिर्माणस्य तदेक फ्याक्ट्रि तादृशी स्थितिः पाठनपद संस्कृतस्य चित्रं समाजे कथं कीदृशं कथं निर्मितं भवति अद्य संस्कृतप्रचारकार्ये अस्माकं रोड् ब्लाक्स् कानि कानि इति चिन्तयति चेत् नम्बर् वन् रोड् ब्लाक् जनानां मनसि संस्कृतविषये या भावना अस्ति सा एव कठिना इति प्रथमभावना प्राचीना इति द्वितीयभावना एवं भिन्नभिन्नभावनाः सन्ति भवन्तः जानन्ति कठिना इति भावना निर्माणं कुत्र अभवत् अस्माकं संस्कृतकक्षासु एव एतादृशपाठ्यक्रमकारणेन पाठनपद्धतिकारणेन शिक्षकाणां कारणेन बहूनि कारणानि सन्ति मूल्याङ्कनपद सर्वाणि अपि कारणानि सन्ति इदानीं शिक्षकाणां स्तरविषये अहम् अनन्तरम् आगच्छामि आहत्य किञ्चित् अहं साङ्ख्यिकवृत्तं ददामि एतदेव सर्वमहं समस्यानां पूर्णवर्णनं करोमि चेत् रुक्मिणीमहोदय वदेत् कृष्णशास्त्री आगत्य बहु रोदनं कृतवान् इति रोदनं मम उद्देशः विनोदेन वदामि रोदनं मम उद्देशः नास्ति किञ्चित् किञ्चित् परिचयं कारयामि तथा तु भवन्तः अपि परिस्थितिं जानन्ति एव तर्हि तत्र सङ्ख्यात्मकदृष्ट्या वक्तव्यं चेत् आहत्य त्रीणि नेशनल् सेकेण्ड्रि एजुकेशन् बोर्ड्स् सन्ति CBSE ICSE NIOS इति पुनः 35 राज्य सेकेण्ड्रि एजुकेशन् बोर्ड्स् सन्ति भिन्नभिन्नराज्येषु केषुचित् राज्येषु बोर्ड् द्वयं त्रयम् अस्ति अतः अहम् आहत्य न 32 क्षम्यतां 32 सेकेण्ड्रि एजुकेशन् बोर्ड्स् सन्ति आहत्य 35 त्रीणि नेशनल् 32 राज्य त्रीणि राज्याणि विहाय एतत् चत्वारि पाण्डिचेरि तमिळ्नाडु नागालेण्ड् मणिपुर् मध्ये न आसीत् इदानीम् आरम्भं कृतवन्तः अनौन्स् कृतवन्तः त्रीणि राज्याणि त्रिषु राज्येषु सेकेण्ड्रि एजुकेशन् मध्ये संस्कृतस्य स्थानं नास्ति बिल्कुल् नास्ति अन्य सर्व सेकेण्ड्रि एजुकेशन् बोर्ड्स् मध्ये
नेशनल भवतु स्टेट भवतु संस्कृतस्य स्थानम् अस्ति परन्तु स्टार्टिंग फ्रॉम एंडिंग विद तत्र भेदः अस्ति क्वचित् चतुर्थकक्षातः क्वचित् षष्ठकक्षातः क्वचित् अष्टकक्षातः आरम्भः भवति क्वचित् अष्टमे समाप्तं भवति क्वचित् दशमे समाप्तं भवति क्वचित् द्वादशे समाप्तं भवति केषुचित् राज्येषु विंशति अङ्कानां संस्कृतं मातृभाषया सह संयुक्तपत्ररूपेण पञ्चाशत् अङ्कानां मातृभाषया सह संयुक्तरूपेण अथवा शत अङ्कानां 150 मार्क्स् कृते केषुचित् राज्येषु थर्ड् लेङ्ग्वेज् रूपेण केषुचित् राज्येषु फस्ट् लेङ्ग्वेज् आर् थर्ड् लेङ्ग्वेज् यथा कथञ्चिदपि बोत् आप्शन्स् सन्ति भिन्नभिन्न काम्बिनेशन्स् सन्ति केषुचित् राज्येषु इङ्ग्लिश् माध्यमविद्यालये संस्कृतं पठितुं शक्नुवन्ति मातृभाषामाध्यमविद्यालये न शक्नुवन्ति एवं भिन्नभिन्न काम्बिनेशन्स् व्यवस्थाः सन्ति भिन्नभिन्न अङ्कानां कृते परन्तु अस्ति प्रकृतम् इति एकः विषयः परन्तु तत्र एकः महान् विषयः इदानीम् अस्माकम् अपायः आगतः इति विषयः नाम त्रीणि यानि नेशनल् बोर्ड्स् सन्ति CBSE, ICSE, अनन्तरम् NIOS इति त्रिषु बोर्ड्स् मध्ये 6th to 8th त्री लेङ्ग्वेज् फार्मुला अस्ति 9th to 10th मध्ये 2 लेङ्ग्वेज् फार्मुला अस्ति आरम्भतः अस्ति भवन्तः जानन्ति 1968 मध्ये एतत् एजुकेशन् पालिसि आगतमासीत् भारतस्य पार्लिमेण्ट् आक्ट् द्वारा तत् पार्लिमेण्ट् आक्ट् अनुसारं 10th पर्यन्तं टिल् द लास्ट् इयर् आफ् सेकेण्डरी स्टडीस् दट् इस् 10th पर्यन्तं त्री लेङ्ग्वेज् फार्मुला शुड् बि इम्प्लिमेण्टेड् पार्लिमेण्ट् आक्ट् अनुसारं reiterated in 1986 by new education in new education policy tadapi tathaiva asit parantu yadyapi sarva rajyeshu idanim all 32 state secondary education boards had or have three language formula up to 10th parantu national boards madhye up to 8th asti idanim 1986 new education policy pressure dwara 1988 मध्ये CBSE 10th पर्यन्तं त्री लेङ्ग्वेज् फार्मुला इम्प्लिमेण्ट् अकरोत् परन्तु विदौट् संस्कृत् तत्र 8th पर्यन्तं तु संस्कृतम् इस् वन् आफ् दि आप्शनल् लेङ्ग्वेजस् परन्तु 9th 10th मध्ये अपि त्री लेङ्ग्वेज् फार्मुला इम्प्लिमेण्ट् कृतवन्तः CBSE मध्ये परन्तु विदौट् संस्कृत् तदा संस्कृतजनाः न्यायालयं गतवन्तः न्यायालये तस्य स्टे आर्डर् अभवत् तदा पुनः टू लेङ्ग्वेज् आगतं 9th 10th मध्ये 1994 मध्ये सुप्रीम् कोर्ट् जज्मेण्ट् अभवत् इन् फेवर् आफ् संस्कृत् जज्मेण्ट् इत्यस्य आपरेटिव् पार्ट् मध्ये लिखितमासीत् संस्कृत् शुड् बि वन् आफ् दि आप्शनल् लेङ्ग्वेजस् इन् द सिलेबस् अण्डर् कन्सिडरेशन् that is three language formula under consideration iti that is in 9th 10th parantu CBSE dwara kim interpretation kritam under consideration iti shabda dvayam parityajya sanskrit should be one of the optional languages we already have it in as one of the optional languages so etasya supreme court ullanganam na bhavati iti uktva punaha three language formula implement na kritam 9th 10th मध्ये संस्कृत आप्शन् अस्ति 9th 10th मध्ये अपि आप्शन् अस्ति 6th to 8th अपि आप्शन् अस्ति परन्तु CBSE मध्ये अतः कश्चन छात्रः षष्ठकक्षातः दशमकक्षापर्यन्तं संस्कृतं पठितुं शक्नोति संस्कृत इस् एस् वन् आफ़् दि आप्शन् सुप्रीम् कोर्ट् एतद् अभवत् इति तेषां व्याख्यानं परन्तु समस्या का इत्युक्ते इदानीं सर्वेषु राज्येषु राज्यशिक्षणप्रमुखाः चिन्तयन्ति 10th मध्ये यत् सेकेण्डरि एजुकेशन् बोर्ड् एक्सामिनेशन् भवति CBSE अथवा नेशनल् बोर्ड्स् मध्ये 10th परीक्षायां 3 सब्जेक्ट्स् अण्ड् 2 लेङ्ग्वेजस् ओन्ली 5 पेपर्स् स्टेट् बोर्ड्स् मध्ये 3 लेङ्ग्वेजस् अण्ड् 3 सब्जेक्ट्स् 6 पेपर्स् भवति अस्माकं छात्राणाम् अन्यायं भवति अधिकं बर्डन् भवति
अतः वयमपि टू लैंग्वेज इम्प्लिमेंट कुर्मः इति राज्येषु आरंभं कृतवन्तः। यदा राज्येषु टू लैंग्वेज फार्मुला आगच्छति टेन्थ मध्ये तदा रीजनल लैंग्वेज भवति इंग्लिश भवति न हिंदी न संस्कृतम्। यदि नाइन्थ टेन्थ मध्ये संस्कृतम् नास्ति कॉलेज मध्ये संस्कृतम् नास्ति यूनिवर्सिटी मध्ये संस्कृतम् नास्ति अपि च केवलं सिक्स्थ टू एइथ संस्कृतम् तर्हि फुल टाइम टीचर अपॉइंटमेंट न भवेत् अथवा छात्र अपि बोर्ड परीक्षार्थम् नास्ति इति सीरियसली न स्वीकरोति भिन्न भिन्न समस्या एतादृश्यः। हरियाणा मध्ये गतम् इदानीं अन्यान्य राज्येषु गुजरात मध्ये अपि गतम् आसीत् अनन्तरं त्रिवर्षपर्यन्तम् अस्माभिः संघर्षः करणीयः अभवत् तदनन्तरम् इदानीं रक्षितं। राजस्थाने अपि गतम् आसीत् बहु संघर्षं कृत्वा इदानीं पुनः त्रि लैंग्वेज एतद् रक्षितवन्तः। परन्तु कियत् कालं वयम् एतद् कर्तुं शक्नुमः वयं न जानीमः। गच्छति इत्यत्र अयम् एकः अपायः तद् एकः विषयः। इदानीम् अपरा केन केन प्रकारेण इदानीं जागतिक डेवलप्मेंट यद्यदस्ति तस्य किञ्चित् परिणामः संस्कृत उपरि अपि कथं भवति इत्यस्य अहम् अपरमेकम् उदाहरणं वदामि। भिन्न भिन्न अन्य डेवलप्मेंट्स 1991 मध्ये नरसिंहराव गवर्नमेंट द्वारा तत्र ओपन एकानमी उद्घाटनं कृतं। मार्केट एकानमी आगता भवन्तः जानन्ति। भारतस्य उत्तम एतदर्थमेव अभवत् तत्र एतन्नास्ति। परन्तु तदा यदा एवं ग्लोबल् एतत् यदा ट्रेंड आगतं विश्वस्य संवादः एतत् सर्वं न्यूनम् अभवत् फ्लाट् वर्ल्ड अभवत् जनानां गमनागमनम् अधिकम् अभवत् सहजतया तत्र इंग्लिश आवश्यकम् इति इंग्लिश भाषा मार्केट एकानमी मध्ये इंग्लिश वृद्धिः जाता। तावत् पर्यन्तं 90 पर्यन्तं भारते इंग्लिश शिक्षणस्य आरम्भः बै एंड लार्ज सामान्य शिक्षणे 5th आरम्भः आसीत्। गवर्नमेंट स्कूल्स मध्ये रूरल एरिया 5th तः आसीत्। परन्तु 90s मध्ये 1st स्टैंडर्ड तः इंग्लिश आरम्भः जातः। 90s पूर्णं समग्र भारतदेशे परिवर्तनम् अभवत्। 2000 अनन्तरं द्वितीय प्रवाहः आगतः चाइना जापान एतद् इत्यादि इत्यादि तदा इंग्लिश इतोपि आवश्यकम्। आईटी बूम कारणतः आईटी एतद् जॉब दद्यात् आईटी बबुल किमपि आसीत् किल .com तत् इत्यादि कारणेन इंग्लिश इतोपि सेकंड वेव आगतम्। तदा इंग्लिश माध्यम इदानीं प्रथम वेव मध्ये इंग्लिश भाषा प्रथम कक्षातः इति द्वितीय तरंग द्वारा इंग्लिश माध्यमं प्रथम कक्षातः इति रूरल एरिया मध्ये अपि इंग्लिश माध्यम विद्यालयः। सो तत् सेकंड वेव। परंतु तस्य परिणामः अनन्तरम् अनन्तरम् क्रेज कथम् इदानीं 2010 तः थर्ड वेव आरंभः अभवत् विदेशी भाषाणां पाठनस्य। फर्स्ट केंद्रीय विद्यालय आरंभः अभवत् एक जॉइंट सेक्रेटरी आसीत् तस्य पुत्री विद्यालये पठति स्म तत्र केंद्रीय विद्यालये एजुकेशन विभागस्य जॉइंट सेक्रेटरी सः तत्र जर्मन पाठः भवेत् इति जर्मन शत विद्यालयेषु तस्य बहु पब्लिसिटी लब्धा। इदानीं सर्वत्र केंद्रीय विद्यालये अभवत् अन्यान्य पब्लिक स्कूल दिल्ली पब्लिक स्कूल सर्वत्र समग्र भारतदे तथा तो विदेशी भाषाणां पाठः पूर्वमपि भवति स्म। परन्तु तत्र केवलं एलीट सोसाइटी मध्ये अथवा अपर मिडिल क्लास तादृश धनिक विद्यालयेषु आसीत्। परन्तु इदानीं तत् सामान्य टाउन्स मध्ये अपि आरम्भः अभवत् विदेशी भाषा पठनस्य थर्ड लैंग्वेज रूपेण विदेशी भाषा पठनस्य इदानीं थर्ड वेव आरम्भः अभवत्। एतस्य सर्वस्य हानिः बलिपशु संस्कृतम्। अन्यभाषाः तिष्ठन्ति संस्कृतस्य बलिपशुत्वम् अयम् नाम सद्य विद्यमान अपायः। तथैव अपरा एतद् नाम
संस्कृतशिक्षणे कथं विद्यालयशिक्षायामपि कथं प्रभावः भवति इत्यस्य एकम् उदाहरणं वदामि. या पारम्परिकसंस्कृतपाठशालाः सन्ति, पारम्परिकसंस्कृतपाठशालासु संख्यां वदामि चेत् इदं समग्रभारतदेशे विद्यालयीयशिक्षायां द्वितीयकक्षातः केषुचित् विद्यालयेषु द्वितीयकक्षातः पाठं कुर्वन्ति. विद्याभारती इति शैक्षिकसंस्थानमस्ति, विद्याभारती ग्रूप् आफ् इन्स्टिट्यूशन्स्, तेषां समग्रभारतदेशे 28,000 स्कूल्स् सन्ति समग्रभारतदेशे. तत्र द्वितीयकक्षातः संस्कृतं पाठयन्ति, एवं द्वितीयकक्षातः द्वादशकक्षापर्यन्तं. तत्र प्लस् टु लेवल् मध्ये भिन्नभिन्नसमस्या अस्ति. अधिकांशराज्येषु केवलम् आर्ट्स् छात्राः, 11th 12th मध्ये आर्ट्स् छात्राः संस्कृतं स्वीकर्तुं शक्नुवन्ति, सैन्स् कामर्स् छात्राः संस्कृतं पठितुं न शक्नुवन्ति, एक्सेप्ट् कर्णाटक एण्ड् 1-2 अदर् स्टेट्स्. सो द्वितीयकक्षातः द्वादशकक्षापर्यन्तम् आहत्य 30 मिलियन् छात्राः संस्कृतं पठन्ति एस् ए फस्ट् लेङ्ग्वेज् आर् एस् ए थर्ड् लेङ्ग्वेज्. तेषां स्तरः कः इति सः भिन्नः विषयः. नम्बर् वैस् अहं वदामि, थर्ड् लार्जेस्ट् स्टुडेण्ट् नम्बर् संस्कृतस्य अस्ति भारते स्कूल् एजुकेशन् मध्ये. पारम्परिकपाठशाला इति यत् कथ्यते, पाठशाला इति वदन्ति अथवा अन्यान्य नाम अस्ति, अधिकांशतः पाठशाला अथवा संस्कृतविद्यालयः इति, गुरुकुल् इति वदन्ति, अस्साम् बङ्गाल् मध्ये टोल् टोल् इति वदन्ति, भिन्नभिन्ननाम्ना प्रचलति. एतासां सङ्ख्या आहत्य पेपर् मध्ये आन् रेकार्ड् 7,000 सन्ति. तत्र परन्तु परीक्षालेखनम् इत्यादि अरौण्ड् 5,000 विद्यालयानां भवति. ग्राण्ट् सम्बन्धे 7,000, परन्तु परीक्षालेखनं 5,000 विद्यालयेषु. एक्सिस्टेन्स् पश्यति चेत् 3,000 अपि न सन्ति. काश्यां भवतां कृते एकम् उदाहरणं यच्छन्, तासां स्थितिः अपि, तस्य डैरेक्ट् रिफ्लेक्षन् संस्कृतशिक्षणे भवति, कथमिति अहम् अनन्तरम् आगच्छामि, परन्तु स्थितिम् अवगच्छन्तु. काश्याम् आन् रेकार्ड् 115 संस्कृतविद्यालयाः सन्ति. अन्वेषणं करोति चेत् 35 विद्यालयाः दृश्यन्ते. अन्यविद्यालयः कुत्र? पण्डितानां स्यूतेषु सन्ति, कोशेषु सन्ति. इदानीम् एतत् आरब्धमस्ति, तत्रापि छात्रसङ्ख्या नास्ति, शिक्षकसङ्ख्या नास्ति. उत्तरप्रदेशे 1,000 इदानीं 20 वर्षेभ्यः पूर्वं 1,400 संस्कृतपाठशालाः आसन्. गतद्वाविंशतिवर्षेभ्यः एकस्मिन्नपि संस्कृतविद्यालये संस्कृतशिक्षक अपायिण्ट्मेण्ट् नाभवत्. इदानीम् आल्मोस्ट् 800 सन्ति, अन्य 400 आल्रेडि पिधानम् अभवत्, यतः टीचर् अपायिण्ट्मेण्ट् नाभवत्. अन्य 800 मध्ये प्रतिवर्षम् इदानीं 100-200 पिधानं प्रचलति, कारणं टीचर् अपायिण्ट्मेण्ट् नास्ति. स्कूल् मेनेज्मेण्ट् जनाः अपि, कमिटी जनाः अपि सन्तुष्टाः. किमर्थं? संस्कृतविद्यालयः नगरमध्ये अस्ति, प्रैम् लेण्ड्. भूमिविक्रयणं करोति चेत् 40 करोर्, 50 करोर्, 70 करोर् धनम् आयाति, 8 कोटि, 3 कोटि इत्यादि इत्यादि. तत् ते परस्परं विभागं कृत्वा कर्तुं शक्नुवन्ति. महत् एतत् टीचर् अपायिण्ट्मेण्ट् नाभवत्. बहुषु राज्येषु इदानीमपि एषा स्थितिः. तदा पुनः छात्राः संख्या अपि दुर्बला एव. प्रत्येकसंस्कृतविद्यालये यदि 200 तेषाम् एतन्मध्ये भवति, रिजिस्टर् मध्ये 200 नामानि भवन्ति पञ्जिकायां, यथा मिनिमम् यावन्तः शिक्षकाः भवन्ति तद् अनुपातेन छात्राः न सन्ति चेत् गवर्मेण्ट् शिक्षकवेतनं न प्राप्नोति, ग्राण्ट् न आगच्छति, अतः छात्राः अपेक्षिताः. अतः शिक्षकः एवं प्रचारं कृत्वा बहूनां नाम एन्रोल्मेण्ट् करोति, छात्राः न आगच्छन्ति. 200 छात्रसङ्ख्या भवति रिजिस्टर् मध्ये, परन्तु प्रत्यक्षतः 10-20 छात्राः भवन्ति. एषा वास्तविकता. परन्तु तद् एतत् प्रचलति स्म, परन्तु गतदश-15 वर्षेषु किं जातं? तत्र कार्यकर्तारः बहु प्रयत्नं कृत्वा, कुत्र एम्प्लाय्मेण्ट् एवेन्यूस् कुत्र कुत्र भवति इत्यादि बहु प्रयत्नं कृतवन्तः. सो तदा
मिलिटरि मध्ये पंडित पोस्ट भवितुमर्हति अथवा कांस्टेबल एप्लि तदपि गवर्नमेंट जॉब्स यत्र कुत्रापि भवितुमर्हति प्राइमरी टीचर भवितुमर्हति एवं भिन्न भिन्न प्रयत्नं कृत्वा एतद् प्राप्तवन्तः लास्ट 20 इयर्स मध्ये नूतन एवेन्यूस उद्घाटितवन्तः सो यदि कस्यचित् समीपे एवं शास्त्री इति सर्टिफिकेट अस्ति सः एवं भिन्न भिन्न गवर्नमेंट तन्मध्ये प्रवेष्टुं शक्नोति अतः एतद् आरब्धं सर्वे एतद् सर्टिफिकेट प्राप्तव्यं ज्ञानं न मध्यमार्गः तदर्थं किं करोति एवं शिक्षक संस्कृत यः प्राचार्यः अस्ति तस्य कृते अपि स्कूल एक्जिस्टेंस कृते स्टूडेंट नंबर आवश्यकं अतः जनान् एनरोल करोति धनं स्वीकृत्य परीक्षायाम् अपि सः पाठं न एतत् करोति किल सः सर्टिफिकेट कापी कारयति न पुस्तकम् एतत् उत्तीर्णं कारयति तस्य एतत् रोजगार समस्या एतावत् कापीयिङ्ग् समस्या अस्ति अहम् एतत् पञ्चषड्वर्षपूर्वं देहल्याम् एक संस्कृतविद्यालये परीक्षां लेखितुं कश्चन उत्तरप्रदेशतः संस्कृतभारती कार्यालये आगतवान् तस्य दशदिनानां परीक्षा आसीत् दशदिनानि संस्कृतभारती कार्यालये वासार्थम् अनुमतिः दीयत अस्तु इति छात्रः सा प्रतिदिनम् आगत्य वर्णनं करोति स्म तत्र कथम् अध्यापकः एव पुस्तकं दत्त्वा लेखयति स्म इत्यादि इत्यादि कापि कर्तुं कथम् अनुमतिः भवति इत्यादि अहं ज्ञातवान् अहं तं संस्कृतविद्यालयं गत्वा अध्यापकं पृष्टवान् किं महोदय भवान् एतादृशं करोति इति अध्यापकः महोदय शास्त्रीजी आप् कहाँ है आप् भवान् कुत्र अस्ति मम समस्याम् अवगच्छतु इति का समस्या इति अहं पृष्टवान् अहं पुस्तकम् उद्घाट्य छात्रं दर्शयामि इतः एतावत् पर्यन्तं लिखतु इति तत् वदामि चेदपि सः तदपि लेखितुं न शक्नोति पुनः भवान् पुस्तकमेव न दर्शयतु इति वदति किं करोमि इति सो सर्वत्र कापीयिङ्ग् परन्तु गुणवत्ता आनेतव्या इति प्रयत्नः अनन्तरं वदामि के के प्रयत्नाः अभवन् इति सो एतस्य एतावत् अतः इदानीं छात्रसङ्ख्या अपि एकदं रिजिस्टर् मध्ये अधिका अस्ति किमर्थं कापीयिङ्ग् कृत्वा ते यत्र कुत्रापि कुटुम्बशास्त्री महोदयः भवन्तः जानन्ति डाक्टर् कुटुम्बशास्त्री पूर्वं सम्पूर्णानन्दविश्वविद्यालये वैस् चान्सलर् अपि आसीत् मध्ये त्यक्तवान् त्यागपत्रं दत्तवान् किमर्थं तत्र गुणवत्ता आनेतव्या इति तेन प्रयत्नः कृतः एतद् कापीयिङ्ग् मास् कापीयिङ्ग् स्थगनीयम् इति सः प्रयत्नं कृतवान् एतावान् विरोधः अभवत् यत् तेन अन्ते एतद् मास्तु एव इति त्यक्त्वा रिसैन् कृत्वा आगतं सः प्रत्यक्षतः परीक्षाकेन्द्राणि गत्वा पश्यति स्म कथं कथम् अस्ति इति सः यदा एवम् एकपरीक्षाकेन्द्रं संस्कृतविद्यालयस्य नाम तत्र 5,000 छात्राः मध्यमशास्त्रीकक्ष्यासु 5,000 छात्राः परीक्षां लिखन्ति अद्भुतं केन्द्रमिदम् इति द्रष्टुं यदा गतवान् एकं 15x15 प्रकोष्ठः तावदेव अन्यत् किमपि नास्ति कक्षा नास्ति संस्कृतविद्यालये बोर्ड् अस्ति 15x15 सर्वं 5,000 अपि बोगस् सो एतादृशानि एव केन्द्राणि अत एव 1,00,000 छात्राः सम्पूर्णानन्दविश्वविद्यालयस्य तत् स्थगयितुं प्रयत्नं कृतवान् तेन एतावान् विरोधः आगतः यत् तेन तत्र कण्टिन्यू कर्तुं शक्यं न भवति यतः एतत् आफीस् कर्मचारी अध्यापक छात्र नेक्सस् किं कर्तुं शक्नोति एकः वैस् चान्सलर् तेन त्यक्त्वा आगतं परन्तु सौभाग्येन तदनन्तरं यः वि सि आगतवान् इदानीमस्ति सः अद्भुतपुरुषः सः एतावत् कठोरतया एतत् कृतवान् यत् सर्वम् इदानीम् एतद् नियन्त्रणे आगतं भवन्तः कल्पनां कुर्वन्ति वा रिजिस्ट्रार् यूनिवर्सिटि रिजिस्ट्रार् आरभ्य आहत्य 82 जनाः इदानीं कारागृहे सन्ति सर्वान् कारागृहं प्रेषयति गवर्नर् फुल् सपोर्ट् अस्ति तदा यत्किमपि वदति गवर्नर् तस्मै सपोर्ट् करोति एतत् बिन्द्याप्रसाद् मिश्र महोदयः पूर्वं लक्नौ विश्वविद्यालये प्रोफेसर् आसीत् बिन्द्याप्रसाद् मिश्र कियत् पर्यन्तं तस्य एतद् अभवत् इति वदामि गतवर्षे तस्य एतत् कस्मिन् मासे सेप्टेम्बर् मासे तस्य गृहे तस्य कार्यालयजनाः तस्य कर्मचारी तस्य पाचक एते सर्वे मिलित्वा तस्मै भोजने विषं मिश्रितवन्तः
पश्चात सह षट दिनानि आईसीयू मध्ये आसीत् तं मारयितुं तस्मिन् प्रकरणे इदानीं पंच जनाः कारागृहे सन्ति एतावत् सर्वं जातं चेदपि सः लखनौ अगत्वा गृहं न गच्छामि कार्यालये एव वासं करोति वीसी चेम्बर् मध्ये अपि च दिने आरक्षकान् सर्वान् स्वीकृत्य रौण्ड् गच्छति सः निर्णयं कृतवान् अहं सम्पूर्णानन्दविश्वविद्यालयं सम्यक् करोमि सम्यक् कृत्वा लखनौ गच्छामि नो चेत् शरीरं परित्यज्य अन्यलोकं गच्छामि द्वयोर्मध्ये एकं सङ्कल्पं कृतवान् भगवतः कृपया एतादृशाः अपि संस्कृतक्षेत्रे सन्ति अतः इदानीं रक्षणकार्यं प्रचलति मध्यप्रदेशे संस्कृत पतञ्जलि संस्कृतप्रतिष्ठानम् इति अस्ति पाठशालानाम् एफिलियेटिङ्ग् बाडि सेकेण्ड्री लेवल् प्रतिष्ठानं तत् तस्य चेर्मेन् आगतः पूर्वं संस्कृतभारती कार्यकर्ता आसीत् तं वयम् उक्तवन्तः भवान् गुणवत्ताम् आनयतु एतद् मास् नकल् एतद् स्थगयतु संस्कृतविद्यालयाः कतिचन पिहिताः भवेयुः भवन्तु नाम बहु पुरातनं इदानीम् एतादृश एतेन किं प्रयोजनं ये केवलं प्रमाणपत्रं ते एव इदानीं सर्वत्र एते एतादृश नकल् कृत्वा कापि कृत्वा ये सर्टिफिकेट् प्राप्तवन्तः ते एव इदानीं विद्यालयेषु संस्कृतशिक्षकाः सन्ति ते किं संस्कृतं पाठयन्ति अतः विद्यालये सर्वत्र संस्कृतशिक्षणस्य गुणवत्ता एवं ह्रासं गता यत् ते एव अनन्तरं बि ए एम् ए कक्षायाम् उच्चशिक्षायामपि संस्कृतगुणवत्ता समाप्ता ते एव अनन्तरं संस्कृतशास्त्री आचार्यकक्षासु आगच्छन्ति तत्रापि गुणवत्ता समाप्ता अतः संस्कृतम् इदानीं गुणवत्ता पूर्णतः शून्यतां गता एतेन कारणेन वयं तद् तत्र के कारणभूताः इति अहं पुनः अग्रे वदामि सो एवम् एतादृशेन एतद् प्रयोजनं नास्ति गृहं यदि बहु प्राचीनं जातं बहुवारं रिपेर् कृतम् इदानीम् एतावत् जीर्णं तत् गृहं पुनः रिपेर् कर्तुं न शक्यते तत् पूर्णतः पातयित्वा नूतनगृहनिर्माणं करणीयम् एक एव मार्गः इति चिन्तनीयं भवति इति भाति सः मध्यप्रदेशपतञ्जलिप्रतिष्ठानस्य अध्यक्षः सूचितः भवान् किञ्चित् एतत् स्ट्रीम्लैन् करोतु सम्यक् करोतु इति सः दृष्टवान् तत्रापि मध्यप्रदेशे